नमस्कारः। अत्र एपीजी पाठशालायां तत्र भवतां समेषां सादरं स्वागतम्। अहं डॉक्टर रामचंद्र शर्मा, सहायक आचार्यः, न्याय वैशेषिक विभागे श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विश्वविद्यालये। अहं तावत् अत्र न्यायसिद्धान्तमुक्तावल्याः शब्दखण्डमाश्रित्य कक्षाः प्रचालयन् अस्मि। तत्र एषा षष्ठी कक्षा। पूर्वकक्षासु शाब्दबोधप्रक्रियायाः निरूपणावसरे ग्रंथकारेण विज्ञापितं यत् शाब्दबोधे पदज्ञानं करणं भवति, वृत्त्या पदजन्य पदार्थोपस्थितिः व्यापारः भवति, पुनः पदार्थानां परस्परं अन्वयबोधरूपः शाब्दबोधः फलं भवति, तत्र शक्तिधीः सहकारिणी भवति। यथोक्तं ग्रंथकारेण पदज्ञानं तु करणं द्वारं तत्र पदार्थधीः शाब्दबोधः फलं तत्र शक्तिधे सहकारिणी। तत्र पदपदार्थ संबंधः वृत्तिः स च शक्तिलक्षणान्तररूपः। तत्र शक्तेः स्वरूपं यथा पूर्वं विज्ञापितं यत् ईश्वरेच्छा शक्तिः, जीवेच्छा वा शक्तिः, सा च अस्मात् पदात् अयमर्थो बोद्धव्यः, इदं पदम् इममर्थं वा बोधयतु इति इच्छारूपिणी भवति। पुनः शक्यार्थसम्बन्धरूपा लक्षणा गृह्यते। वृत्त्या पदार्थोपस्थितौ सत्यां शाब्दबोधो जायते। इदानीं लक्षणायाः स्वरूपनिरूपणक्रमः विद्यते। तत्र ग्रंथकारेण लक्षणायाः स्वरूपं यथा विज्ञापितं तदिदानीं संप्रस्तूयते। तत्र शाब्दबोधप्रक्रियानिरूपणावसरे विज्ञापितं यत् शाब्दबोधे पदज्ञानं करणं भवति, वृत्त्या पदजन्य पदार्थस्मृतिर्व्यापारो भवति, वृत्तिश्च पदपदार्थसम्बन्धरूपा द्विविधा विज्ञापिता शक्तिः लक्षणा च। तत्र साक्षात् सम्बन्धः शक्तिः अभिधा वा इति बोद्धव्यम्, सा च अस्मात् पदादयमर्थो बोद्धव्यः इति, इमं पदम् इमम् अर्थं बोधयतु इति वा ईश्वरेच्छारूपिणी जीवेच्छारूपिणी वा ग्राह्य। द्वितीया वृत्तिस्तावल्लक्षणेति शास्त्रकारैः सम्प्रतिपादितम्। लक्षणया स्वार्थबोधकं पदं लक्षकम् इत्युच्यते। तत्र का नाम लक्षणा, किं तस्याः स्वरूपम् इति जिज्ञासायां सत्यां तस्याः स्वरूपं ग्रंथकारैः यथा निरूपितं तथा इत्थं बोध्य। शाब्दबोधे पदार्थोपस्थापनाय द्विविधो व्यापारोऽङ्गी क्रियते, मुख्यः अमुख्यश्च। तत्र मुख्यो व्यापारः शक्तिः अविधा वा। यत्र तु शक्त्यात्मकेन मुख्यव्यापारेण पदजन्यपदार्थोपस्थितिर्जायते तत्र सोऽर्थो मुख्यो भवति। तत्र यदि पदार्थानां परस्परम् अन्वयस्य अनुपपत्तिर्भवति अथवा तादृशार्थे वक्तुः तात्पर्यानुपपत्तिर्भवति तदा तत्र यः अमुख्यः व्यापारः शाब्दबोधार्थं परिगृह्यते सा एव लक्षणा इति पदेन व्यवहारविषयो भवति। लक्षणायाः स्वरूपं प्रतिपादयन्
ग्रंथकारेण समुदीरितम्। लक्षणा शक्य संबंध तात्पर्यानुपपत्तितः। तात्पर्यमिदं यत् शक्यस्य शक्त्या समुपस्थापितस्य अर्थस्य यः तत्संबंधिनी संबंधः स एव लक्षणा इति उच्यते। तथा च मुख्यार्थवाचक पदस्य अमुख्ये अर्थे या वृत्तिः सा लक्षणा इति बोध्यम्। कारिकार्थस्य विवरणं कुर्वन् ग्रंथकारो निगदति। गंगायां घोष इत्यादौ गंगापदस्य शक्यार्थे प्रवाहरूपे घोषस्य अन्वयानुपपत्तिः तात्पर्यानुपपत्तिर्वा यत्र प्रतिसंधीयते तत्र लक्षणया तीरस्य बोधा इति। सा च शक्य संबंध रूपा। तथा हि प्रवाह रूप शक्यार्थ संबंधस्य तीरे गृहीतत्वात् तीरस्य स्मरणम् ततः शब्द बोधा इति अयम् अभिप्रायः। गंगायां घोषः इत्यस्मिन् वाक्य प्रयोगे गंगापदस्य अर्थः विद्यते भगीरथ रथखातावच्छिन्न जलप्रवाहः। सप्तमी विभक्तेर अर्थः अस्ति अधिकरणम्। घोषो नाम आभीरपल्ली रूप गृह विशेषः। तादृश जलाधिकरण को घोषो अनुपपन्ना। जलप्रवाहे घोष संबंधस्य असंभवात्। तथा च पूर्वोक्त वाक्य प्रयुक्त पदार्थानां परस्परम् अन्वयानुपपत्तिः अस्ति। इत्थं मुख्य व्यापारेण शक्त्यात्मकेन न वाक्यार्थबोधः संभवति। अतः कश्चित् अमुख्यो व्यापारः तत्र तात्पर्य विषयतया संग्राह्यः स च शक्यार्थ संबंध रूप एव परिकल्पनीयः। तत्र गंगापदस्य शक्यार्थस्तादृश जलप्रवाहः तस्य साक्षात् संबंधः प्रवाहाव्यवहित तीरे विद्यते। तथा च स एव संबंधः गंगापदेन तादृश त्रीररूपार्थावबोधाय अमुख्यो लक्षणारूपो व्यापारो बोध्यः। इत्थं च शक्य संबंधो लक्षणा इति लक्षणायाः स्वरूपं परिग्राह्यम्। अन्वयानुपपत्तिः तात्पर्यानुपपत्तिर्वा लक्षणाया बीजम्। मुख्यार्थस्य अन्वयानुपपत्तिर्यत्र प्रतिसंधीयते तत्र तादृश शक्य संबंधरूपा लक्षणा परिकल्प्यते। कुत्रचित् अन्वयानुपपत्त्यभावेऽपि तात्पर्यानुपपत्त्यापि लक्षणा भवति। तात्पर्यं नाम वक्तुरिच्छा। तथा च वक्तुरिच्छाया विषयो यत्र वाक्यार्थतया न गृह्यते तत्र तात्पर्यानुपपत्तिः प्रतिसंधीयते तदधीना लक्षणा च परिकल्प्यते। अत्र अन्वयानुपपत्तेर्लक्षणाबीजत्वं ग्रंथकारैः यथा प्रतिपादितम्। अन्वयोनाम पदार्थानां आकांक्षादिवशात् परस्परं संबंध। वाक्यश्रवणानन्तरं प्रथमतः शक्त्या पदार्थानां उपस्थितिर्जायते। समुपस्थितेषु पदार्थेषु आकांक्षादिवशात् परस्परं अन्वयो जायते। स एव शाब्दविषयो वाक्यार्थतया परिगृहीतो भवति। यत्र कुत्रचिद् वाक्ये वक्ता तात्पर्यवशात् तादृशवाक्यस्य प्रयोगं करोति यत्र उपस्थित मुख्यार्थानां परस्परं अन्वयो बाधितो भवति। यथा प्रकृते गंगायां घोषः। इत्यत्रैव गंगाधिकरणको घोषोनुपपन्नोतः पदार्थानां अन्वयानुपपत्त्या तत्र गंगापदस्य तादृश प्रवाहाव्यवहित तटे लक्षणा स्वीक्रियते। गंगापदं तादृश तटबोधनेच्छया समुच्चरितम् इति वक्तुरिच्छा तत्र प्रतिसंधीयते। तथा च गंगापदं तीरलक्षकं भवति।
ತೇನ ತಾದೃಶ ತೀರರೂಪಾರ್ಥ ಸ್ಮರಣಾನಂತರಂ ತತ್ರ ಘೋಷ ಪದಾರ್ಥಸ್ಯ ಅನ್ವಯ ಸಂಜಾಯತೆ ತೇನ ಗಂಗಾ ವ್ಯವಹಿತ ತಟೇ ಘೋಷ ಇತ್ಯಾಕಾರಕ ಶಾಬ್ದಬೋಧೋ ನಿಷ್ಪದ್ಯತೆ ಅತಃ ಅನ್ವಯಾನುಪಪತ್ತಿ ಲಕ್ಷಣಾಯಾ ಬೀಜಂ ಅಸ್ತಿ ಇತಿ ಪ್ರಥಮತಃ ಪರಿಗ್ರಾಹ್ಯಂ. ಅತ್ರ ಗ್ರಂಥಕಾರೇಣ ತಾತ್ಪರ್ಯಾನುಪಪತ್ತೇರೇವ ಲಕ್ಷಣಾಬೀಜತ್ವಂ ಪ್ರಾಮುಖ್ಯೇನ ಸಮುಪಸ್ಥಾಪಿತಂ. ತತ್ರ ತೇನೋಕ್ತಂ ಪರಂತು ಯದಿ ಅನ್ವಯಾನುಪಪತ್ತಿರ್ ಲಕ್ಷಣಾಬೀಜಂ ಸ್ಯಾತ್ ತದಾ ಯಷ್ಟಿಃ ಪ್ರವೇಶಯ ಇತ್ಯತ್ರ ಲಕ್ಷಣ ನ ಸ್ಯಾತ್. ಯಷ್ಟಿಷು ಪ್ರವೇಶಾನ್ವಯಾನುಪಪತ್ತೇ ಅಭಾವಾತ್ ತತ್ರ ಯಷ್ಟಿ ಪ್ರವೇಶೇ ಭೋಜನ ತಾತ್ಪರ್ಯಾನುಪಪತ್ಯ ಯಷ್ಟಿಧರೇಷು ಲಕ್ಷಣ ಇತಿ. ಅತ್ರ ವಾಕ್ಯಾರ್ಥ ವಿಚಾರ ಕರಣೀಯ. ವಾಕ್ಯಮಿದಂ ಕುತ್ರಚಿತ್ ಸಮಷ್ಟಿ ಭೋಜನಾವಸರೆ ಯಷ್ಟಿಧರಾಣಾಂ ಯತೀನಾಂ ಸರ್ವಪ್ರಥಮಂ ಭೋಜನಾಯ ತೇಷಾಂ ಯಥಾಯೋಗ್ಯ ಸ್ಥಾನೇ ಪ್ರವೇಶಾಯ ಕೇನಚಿತ್ ಪ್ರಯೋಜಕ ವೃದ್ಧೇನ ಪ್ರಯೋಜ್ಯ ವೃದ್ಧಂ ಪ್ರತಿ ಸಮುಚ್ಚಾರಿತಂ. ಯಷ್ಟಿಃ ಪ್ರವೇಶಯ ಇತಿ. ಅತ್ರ ಯಷ್ಟಿಪದಂ ದಂಡವಾಚಕಂ ತಥಾಚ ಶಕ್ಯಾರ್ಥೋ ದಂಡ ತಸ್ಯ ಚ ಪ್ರವೇಶನಕ್ರಿಯಾನ್ವಯೋ ನಾನುಪಪನ್ನಃ ದಂಡಾನಾಮಪಿ ಯಥಾ ಕಥಂಚಿತ್ ತತ್ರ ಪ್ರವೇಶ ಸಂಭವಾತ್. ಅತಃ ಅತ್ರ ವಾಕ್ಯೇ ಶಕ್ಯಾರ್ಥಾನಾಂ ಪರಸ್ಪರಂ ಅನ್ವಯಾನುಪಪತ್ತಿಃ ನಾಸ್ತಿ. ಯದಿ ಅನ್ವಯಾನುಪಪತ್ತಿರೇವ ಲಕ್ಷಣಾಬೀಜಂ ಸ್ಯಾತ್ ತದಾ ಅತ್ರ ಯಷ್ಟಿಪದಸ್ಯ ಯಷ್ಟಿಧರೇಷು ಲಕ್ಷಣ ನ ಸ್ಯಾತ್ ಭವತಿ ಚ ಲಕ್ಷಣ. ಅತಃ ಏತಾದೃಶ ವಾಕ್ಯಸ್ಥಳೆ ತಾತ್ಪರ್ಯಾನುಪಪತ್ತಿರೇವ ಲಕ್ಷಣಾಬೀಜತಯ ಪರಿಗ್ರಾಹ್ಯ. ಯಷ್ಟಿ ಪ್ರವೇಶೇ ಭೋಜನ ತಾತ್ಪರ್ಯಸ್ಯಾನುಪಪತ್ತಿ ಅಸ್ತಿ ನಹಿ ಯಷ್ಟೀನಾಂ ಭೋಜನೇಚ್ಛಯ ತಾದೃಶ ವಾಕ್ಯಂ ಸಮುಚ್ಚರಿತಂ ಸಂಭವತಿ. ಅತಃ ತಾತ್ಪರ್ಯಾನುಪಪತ್ಯ ಅತ್ರ ಯಷ್ಟಿಪದಸ್ಯ ಯಷ್ಟಿಧರೇಷು ಲಕ್ಷಣ ಪರಿಕಲ್ಪ್ಯತೆ. ಏವಮೇವ ಕಾಕೇಭ್ಯೋ ದಧಿರಕ್ಷ್ಯತಾಂ ಇತ್ಯತ್ರಾಪಿ ಲಕ್ಷಣಾಯಾ ಸ್ವರೂಪಂ ಪರಿಗ್ರಾಹ್ಯಂ. ಅಸ್ಯ ವಾಕ್ಯ ಪ್ರಯೋಗಸ್ಯ ಪ್ರಕರಣ ತಾವತ್ ಪರಿಕಲ್ಪ್ಯತಾಂ ತಥಾಹಿ ಕಾಚಿನ್ ಮಾತಾ ಗೃಹಾಂಗಣೆ ಸೂರ್ಯಕಿರಣ ಸಂಯೋಗಾರ್ಥಂ ಕಿಂಚಿತ್ ದಧಿಭಾಂಡಂ ಸಂಸ್ಥಾಪ್ಯ ಸ್ವಕೀಯಂ ಬಾಲಂ ಪ್ರತಿ ವದತಿ ಕಾಕೇಭ್ಯೋ ದಧಿರಕ್ಷತಾಂ ಇತಿ. ತತ್ರ ನ ಕೇವಲಂ ಕಾಕೇಭ್ಯಃ ದಧಿರಕ್ಷಣೀಯಂ ಭವತಿ ಅಪಿತು ಕುಕ್ಕುಟ ಬಿಡಾಲ ಸಾರಮೇಯಾದಯಃ ಸರ್ವೇಪಿ ಯೇ ದಧ್ಯುಪಘಾತಕಾಃ ಸಂತಿ ತೇಭ್ಯಃ ಸರ್ವೇಭ್ಯ ಏವ ದಧಿರಕ್ಷಾ ಕರಣೀಯಾ ಭವತಿ. ಅತಃ ತತ್ರ ಕಾಕಪದಸ್ಯ ದಧ್ಯುಪಘಾತಕೇ ಲಕ್ಷಣ ಕ್ರಿಯತೆ ಸರ್ವತೋ ದಧಿರಕ್ಷಾಯಾಃ ತಾತ್ಪರ್ಯ ವಿಷಯತ್ವಾತ್ ವಕ್ತುರಿಕ್ಷೈವ ತಾತ್ಪರ್ಯಂ. ತಥಾಚ ಪೂರ್ವೋಕ್ತ ವಾಕ್ಯಪ್ರಯೋಗಕಾಲೇ ವಕ್ತುರಿಚ್ಛಾ ವಿದ್ಯತೆ ಯತ್ ಸರ್ವೇಭ್ಯಃ ದಧ್ಯುಪಘಾತಕೇಭ್ಯಃ ದಧಿರಕ್ಷಾ ವಿಧೀಯತಾಂ ಇತಿ. ಅತಃ ಅತ್ರ ಕಾಕ ಸಾಧಾರಣೋ ಧರ್ಮೋ ಯೋ ದಧ್ಯುಪಘಾತಕತ್ವರೂಪಃ ತದೇವ ಲಕ್ಷತಾವಚ್ಛೇದಕತಯ ಬೋಧ್ಯಃ. ತಥಾಚ ಯಾವದ್ ದಧ್ಯುಪಘಾತಕತ್ವಾವಚ್ಛಿನ್ನೇ ಕಾಕಪದಸ್ಯ ಲಕ್ಷಣ ಭವತಿ. ಅತಃ ತಾತ್ಪರ್ಯಾನುಪಪತ್ತಿರೇವ ಲಕ್ಷಣಾಯಾ ಬೀಜಂ ಇತಿ ಸಮವಧಾರಣೀಯಂ. ಯತಃ ಪ್ರಕೃತೇ ಸರ್ವಥಾ ಮುಖ್ಯಾರ್ಥಸ್ಯ ಬಾಧೋ ನಾಸ್ತಿ ಅತಃ ಅನ್ವಯಾನುಪಪತ್ತೇಃ ಅಭಾವಃ ನಾಸ್ತಿ. ಅತಏವ ಗ್ರಂಥಕಾರೇಣ ತಾತ್ಪರ್ಯಾನುಪಪತ್ತೇರೇವ ಲಕ್ಷಣ ಬೀಜತ್ವಂ ಪರಿಗೃಹೀತಂ. ಅಗ್ರೆ ಛತ್ರಿಣೋ ಯಾಂತಿ ಇತಿ ವಾಕ್ಯೇಪಿ ಲಕ್ಷಣ ಸ್ವೀಕ್ರಿಯತೆ.
सा कथं भवति इति बोध्यम्। अस्य वाक्यस्य प्रयोगः कस्मिन् प्रकरणे इति विचिन्तनीयम्। मार्गे कस्यचित् राज्ञः परिकरो गच्छन् विद्यते, तमेव दृष्ट्वा कश्चित् स्वसहचारिणं प्रति वाक्यमिदं प्रोच्चारयति छत्रिणो यान्ति इति। तस्मिन् परिकरे केचित् छत्रधारिणः सन्ति, केचिच्च तद्रहिता एव गच्छन्ति। अर्थात् सर्वे छत्रिणः न सन्ति, सर्वेषां कृते अत्र छत्री इति पदप्रयोगः कृतो विद्यते। अतः अत्र छत्रिपदस्य एकसार्थवाहित्वविशिष्टे छत्रिपदातिगजतुरगादिघटितसमूहे लक्षणा स्वीक्रियते। एकसार्थवाहित्वेन छत्रि तदन्ययोर्बोधस्य अत्र तात्पर्यविषयत्वात्। अतः मुख्यार्थबाधाभावेऽपि तात्पर्यानुपपत्त्या लक्षणा भवतीति समवधारणीयम्। तात्पर्यानुपपत्तेर्लक्षणाबीजत्वं सम्पोषयन् अग्रे ग्रन्थकारो निगदति, यदि च अन्वयानुपपत्तिर्लक्षणाबीजं स्यात् तदा क्वचित् गङ्गापदस्य तीरे, क्वचित् घोषपदस्य मत्स्यादौ लक्षणेति नियमो न स्यात् इति। अयं भावः यत्र वाक्ये येन वक्त्रा यदर्थबोधनतात्पर्यमुद्रया यत् पदम् उच्चारितं तत्पदं तस्मिन्नर्थ एव लाक्षणिकं नेतरत्र इति नियमः भवति। परन्तु यदि अन्वयानुपपत्तिरेव लक्षणाबीजं स्यात् तदा गङ्गायां घोष इत्यत्र क्वचित् गङ्गापदस्य तीरे, क्वचित् घोषपदस्य च मत्स्यादि जलचरजन्तौ लक्षणा न स्यात्। यतः यत्र गङ्गापदस्य तीरे तात्पर्यग्रहः, घोषपदस्य च मत्स्यादौ तात्पर्यग्रहः, तादृशस्थले घोषस्य तीरे मत्स्यादीनां च जलप्रवाहरूपे अर्थे अन्वयानुपपत्तिर्नास्ति। तीरे घोषान्वयस्य, जलप्रवाहे च मत्स्यान्वयस्य उपपन्नत्वात्। तथा च अन्वयानुपपत्तेः लक्षणाबीजत्वस्वीकारे पूर्वोक्तनियमस्य भङ्गप्रसङ्गो ज्ञेयः। अतः तात्पर्यानुपपत्तिरेव लक्षणाबीजत्वेन सङ्ग्राह्या। तात्पर्यानुपपत्तिर्नाम पदविशेष्यक स्वशक्यार्थबोधेच्छयोच्चरितत्वाभावनिर्णय स च लक्षणाबीजम्, अर्थात् लक्षणाज्ञानं प्रति हेतुविधया प्रयोजकं भवति। तथा हि गङ्गादिपदं तीरादिलक्षकं स्वशक्यार्थविषयकबोधेच्छा प्रयोज्य उच्चारणविषयत्वाभाववत्त्वे सति बोधजनकत्वात् इत्यनुमानेन तत्र पदनिष्ठा लक्षणावृत्तिः अनुमीयते। इदानीं लक्षणायाः भेदाः कति इति सङ्ग्राह्यम्। लक्षणा प्रथमं द्विधा विभज्यते, केवललक्षणा, लक्षितलक्षणा च। यत्र साक्षात् शक्यार्थसम्बन्धः प्रतीयते सा केवललक्षणा इत्युच्यते। यत्र च परम्परया शक्यार्थसम्बन्धप्रतीतिः सा लक्षितलक्षणा इत्युच्यते। केवललक्षणापि द्विधा विभक्ता, जहत्स्वार्था अजहत्स्वार्था च। केचित् जहद् अजहत्स्वार्था नाम्नीं लक्षणामपि प्रतिपादयन्ति। एतेषां स्वरूपम् इदानीं सङ्ग्राह्यम्। प्रथमा जहत्स्वार्था लक्षणा। यत्र लक्षणायां लक्षकपदं सर्वथा स्वार्थं परित्यज्य स्वशक्यार्थसम्बन्धिनम् अर्थविशेषं समुपस्थापयति सा जहत्स्वार्था लक्षणा इत्यभिधीयते। यथा गङ्गायां घोषः इत्यस्मिन् वाक्ये गङ्गापदं
स्व शक्यार्थम भगीरथ रथ खातावच्छिन्न जल प्रवाह रूपम सर्वथा परित्यज्य। तादृश प्रवाह संबंधी तीर रूपम अर्थम बोधयति। अतः एषा लक्षणा जहत्स्वार्था विज्ञेया। अजहत्स्वार्था यत्र लक्षक पदम स्व शक्यार्थ परित्यागम विनैव तत्समान धर्म प्रकारेण पदार्थांतरम समुपस्थापयति सा अजहत्स्वार्था लक्षणा इत्युच्यते। यथा काकेभ्यो दधिरक्षताम्। अत्र काकपदस्य दध्युपघातके लक्षणा। सर्वतो दधिरक्षायाः तात्पर्य विषयत्वात् दध्युपघातकास्तावत् काक कुक्कुट विडालादयः सन्ति। तेषु सर्वेषु दध्युपघातकत्व धर्मः विद्यते। तथा च दध्युपघातकत्वेन रूपेण समान धर्मेण शक्याशक्योभय पदार्थ प्रतीतिः अत्र काकपदेन विधीयते। अतः अत्र काकपद शक्यार्थ अपरित्यागेनैव तत्र अन्यस्य अर्थस्य प्रतीतिः क्रियते। अतः एषा लक्षणा अजहत्स्वार्था लक्षणा इत्युच्यते। एवमेव छत्रिणो यान्ति इत्यत्रापि छत्रिपदं स्वशक्यार्थ छत्रविशिष्ट पुरुषरूपम् अपरित्यज्यैव एकसार्थवाहित्वेन रूपेण छत्रि तदन्ययोर् बोधकं भवति। अतएव एषा लक्षणापि अजहत्स्वार्था लक्षणा इति बोध्यम्। वेदान्तिनस्तावत् जहद अजल्लक्षणाम् अङ्गीकुर्वन्ति। तद्यथा सोऽयं देवदत्तः इत्यस्मिन् वाक्ये स इति तत्कालविशिष्टं देवदत्तं विज्ञापयति। अयम् इति पदम् एतत्कालविशिष्टं देवदत्तं विज्ञापयति। तत्र कालवैशिष्ट्यभेदेन उभयोः अभेदः कथमपि प्रत्याययितुं न शक्यते। तथा च अभेदप्रतीतीच्छया उच्चरितवाक्यार्थान्वये बोधस्य अत्र बाधः विद्यते। तत्कालवैशिष्ट्य एतत्कालवैशिष्ट्यरूपं विशेषणांशं शक्यार्थरूपं परित्यज्य विशेष्यांशरूपे शुद्धे शक्यार्थे देवदत्तरूपे अभेदबोधः लक्षणया पर्यवश्यति। अत्र च शक्यार्थ विशेषणांशः परित्यज्यते विशेष्यांशश्च परिगृह्यते। अत एव एषा लक्षणा जहद अजहत्स्वार्था लक्षणेति विज्ञाप्यते। एवमेव तत्त्वमसि इति वाक्ये जीव ब्रह्मैक्य प्रतिपादनेच्छया प्रोच्चारिते तत्पदेन परोक्षत्व सर्वज्ञत्वादि विशिष्ट चैतन्यं शक्यार्थतया परिगृह्यते। त्वं पदेन च अपरोक्षत्व अल्पज्ञत्वादि विशिष्ट चैतन्यं समुपस्थाप्यते। तत्र विशेषणांशतया प्रतीयमानयोः परोक्षत्वादि धर्मयोः परस्परं विरोधात् वाच्यार्थयोः ऐक्यं कदापि प्रत्याययितुं न शक्यते। विशेषणांशं परोक्षत्वापरोक्षत्वादि रूपं परित्यज्य विशेष्यांशे शुद्धचैतन्यरूपे अर्थे अभेदबोधः लक्षणया पर्यवश्यति। अतः एषा जहद अजहद लक्षणा इत्युच्यते। इदानीं लक्षितलक्षणायाः स्वरूपं विज्ञापयन् ग्रंथकारः समुदीरयति यत् यत्र तु शक्यार्थस्य परंपरारूपा लक्षणा सा लक्षितलक्षणा इत्युच्यते। यथा द्विरेफादिपदात् रेफद्वयसंबंधो भ्रमरपदे ज्ञायते भ्रमरपदस्य च संबंधो भ्रमरे ज्ञायते इति तत्र लक्षितलक्षणा इति। अयं भावः द्विरेफो गुञ्जति इति द्विरेफपदं भ्रमरस्य बोधकमस्ति किन्तु साक्षान्नास्ति। तथा हि द्वौ रेफौ यत्र स द्विरेफः
इति वित्पत्या रेफद्वय संबंधः तावत् प्रथमं भ्रमरपदे गृह्यते यतो हि तत्र रेफद्वय समावेशो विद्यते। पुनः भ्रमरपदेन च तादृश भ्रमररूपोऽर्थः परिगृह्यते तथा च दुरेफपदं परंपरा संबंधरूपां लक्षितलक्षणां अधिकृत्यैव भ्रमरपदार्थस्य लक्षकं भवति। अतः अत्र लक्षितलक्षणा ज्ञेया। अत्रेदं बोध्यं शक्य परंपरा संबंधरूपा लक्षणा लक्षितलक्षणा इत्युच्यते। सा च प्रकृते दुरेफपदे स्ववाच्य रेफद्वय घटित पदवाच्यत्वरूपा ग्राह्या। तथा हि प्रकृते वाक्यश्रोता द्विरेफपदस्य शक्यार्थे रकारद्वय घटिते भ्रमरपदे तादृश गुञ्जनक्रियानुपपत्तिं परिज्ञाय लक्षणया मधुपरूपमर्थम् अवधारयति। अत्र द्विरेफपदस्य साक्षात् संबंधो मधुपे नास्ति किंतु रेफद्वय संबंधो भ्रमरपदे गृह्यते तस्य च मधुपेन सह शक्त्यात्मकः संबंधः इति परंपरा संबंधरूपा लक्षणा अत्र भवति। तथा च स्वसंबंधी संबंधरूपत्वात् एषा लक्षणा लक्षितलक्षणेति व्यवह्रियते। इदानीं लाक्षणिकपदम् अनुभावकं भवति इति न वा इति विचारः अस्ति। तत्र तत्तदर्थविषयकशाब्दबोधं प्रति तत्तदर्थशक्त तत्तत्पदज्ञानं हेतुः इत्येवं कार्यकारणभावः। तथा च लाक्षणिकपदात् कथं शाब्दबोधः इत्याशङ्कायां ग्रन्थकारः निगदति किन्तु लाक्षणिकं पदं नानुभावकम्। लाक्षणिकार्थस्य बोधे तु पदान्तरं कारणम्। शक्तिलक्षणान्यतरसम्बन्धेनेतरपदार्थान्वित स्वार्थबोधं प्रति पदानां सामर्थ्यावधारणात् इति अयं भावः पूर्वोक्तिनियमः सार्वत्रिकः अस्ति। तच्छक्तपदस्यैव तच्छाब्दबोधे हेतुत्वं। तर्हि लाक्षणिकं पदं न लक्ष्यार्थे सक्तं तर्हि तेन कथं शाब्दबोधो निष्पद्येत। अत्र ग्रन्थकारेण उक्तं यत् वस्तुतः लाक्षणिकपदं शाब्दबोधजनकं न भवति। लाक्षणिकार्थस्य अन्वयबोधं प्रति तु लक्षकपदसमभिव्याहृतपदान्तरमेव कारणं ग्राह्यं। यथा गङ्गायां घोष इत्यत्र तादृशतीरलक्षकगङ्गापदेन सह समभिव्याहृतं घोषपदमेव कारणं। घोषपदं तावद् आभीरपल्लीरूपे स्वार्थे शक्तं तथा च गङ्गापदलक्षिततीराद्यन्वितघोषपदार्थस्य उपस्थापकं घोषपदमेव तत्र शाब्दबोधजनकं भवति। शक्तिलक्षणान्यतरसम्बन्धेन इतरपदार्थान्वितस्वशक्त्यार्थविषयकशाब्दबोधं प्रति तत्तदर्थशक्तानां पदानामेव सामर्थ्यस्य स्वीकृतत्वात् अतः लाक्षणिकपदस्य नानुभावकतेति ग्रन्थकृताम् आशयः। इदानीम् अद्यतनीयायाः कक्षायाः यो हि विषयः सः सङ्ग्राह्यः शक्यसम्बन्धो लक्षणा। तत्र तात्पर्यानुपपत्तिरेव लक्षणायाः बीजं। सा द्विविधा केवललक्षणा लक्षितलक्षणा च। तत्र साक्षात् शक्यार्थसम्बन्धः केवललक्षणा यथा गङ्गायां घोष इत्यादौ। शक्यार्थपरम्परासम्बन्धो लक्षितलक्षणा यथा द्विरेफो गुञ्जति इत्यादौ। केवललक्षणापि द्विविधा जहत्स्वार्था अजहत्स्वार्था च। तत्र जहत्स्वार्था यथा गङ्गायां घोष इत्यादौ। अत्र लक्षकपद शक्यार्थस्य सर्वथा त्यागो विधीयते। अजहत्स्वार्था यथा काकेभ्यो दधिरक्षताम्
इत्यादौ शक्य लक्ष्योभयार्थयोः तत्समान धर्मेण संग्रहो भवति, अतः शक्यार्थस्य परित्यागः न क्रियते। यथा काकपदस्य दध्युपघातके लक्षणा, तथा च शक्य लक्ष्य काकाकाकोभय वृत्तिधर्मेण दध्युपघातकत्वेन रूपेण शक्य लक्ष्यार्थयोरुभयोरपि शाब्दबोधे भानं भवति। कैश्चित् जहद अजहद स्वार्था नामनि लक्षणापि अंगीक्रियते। यत्र शक्यार्थस्य एकांशः परित्यज्यते अन्यांशश्च परिगृह्यते, यथा सोयं देवदत्तः तत्त्वमसि इत्यादि वाक्ये। तत्र सोयं देवदत्तः इत्यत्र तत्कालवैशिष्ट्य एतत्कालवैशिष्ट्यरूपं विशेषणांशं परित्यज्य अभिन्ने देवदत्ते अभेदबोधो जायते। एवमेव तत्त्वमसि इत्यत्रापि सर्वज्ञत्व असर्वज्ञत्व रूप विशेषणांश परोक्षत्व अपरोक्षत्व रूप विशेषणांशं परित्यज्य केवलं शुद्ध चैतन्य रूपे विशेष्यांशे बोधो जायते। इत्थं विरुद्धांश परित्यागेन अविरुद्धांशे या लक्षणा गृह्यते सा जहत अजहत स्वार्था लक्षणा अस्ति इति प्रतिपाद्यते। अत्र निष्कर्षतया इदं सममधारणीयं यत् वृत्त्या पदार्थोपस्थितौ सत्यामेव पदार्थानां परस्परं अन्वयबोधः गृह्यते। यावत् वृत्तिज्ञानं न भवति तावत् पदज्ञानानन्तरमपि पदार्थोपस्थितिः नैव जायते। अतः सम्यक् पदार्थोपस्थित्यर्थं वृत्तिज्ञानं परमावश्यकं, शक्तिज्ञानं लक्षणाज्ञानं च। तथा च यथा अस्मिन् क्रमे लक्षणाया स्वरूपं मया विज्ञापितं तत् अवधारणीयं, लक्षणायाः भेदाः ये प्रतिपादिताः तेषामपि स्वरूपं समवधारणीयं, तेन च शाब्दबोधप्रक्रियायाः समग्रबोधो जायते। शक्ति लक्षणयोः ज्ञानेनैव वस्तुतः पदार्थानां स्मृत्या समुपस्थितिः भवति, अतः ग्रंथकारैः उभयोः स्वरूपं निरूपितम्। अत्र विषये आलंकारिकाः व्यञ्जनानाम्नीमपि वृत्तिम् अंगीकुर्वन्ति। ते कथयन्ति यत् गंगायां घोषः इत्यादौ लक्षणया गंगापदेन तीरे समुपस्थिते तत्र यत् शैत्यपावनत्वादि प्रतीतिर्भवति सा व्यञ्जनावृत्त्या भवति। नैयायिकैः तन्मतं नाङ्गीक्रियते, यतोहि तादृशबोधानन्तरं मनसैव तादृशशैत्यपावनत्वप्रतीतिः सम्भवति, अतः मानसबोधरूपता एव तस्य अङ्गीक्रियते नैयायिकैः। तेषां मते अतिरिक्तवृत्तेः कल्पनायाः आवश्यकता नास्ति। अतः शक्ति लक्षणा एव वृत्तिरूपेण गृह्यते, सा च शाब्दबोधार्थम् अवश्यं विज्ञेया। इत्येवं लक्षणायाः स्वरूपं संविज्ञाप्य अत्रैव विरमामि। इति शं नमस्कारः।